मात्मने नमः। अथ द्वादशोऽध्यायः। अर्जुनवाच एवं सततयुक्ताये भक्तास्त्वं पर्युपासते ये चाप्यक्षरं व्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्युपेताः ते मे युक्ततमा मतः। ये त्वक्षरमनिर्देश मा व्यक्तं पर्युपासते सर्वत्र गं चिन्तयं च कूटस्थमचलं ध्रुवम् समनिन्द्रिये ग्रामम् सर्वत्र समबुद्धया। जोर से बोलो। ते प्राप्नुवन्तु मामेव सर्वभूतहिते रतः। क्लेशो अधिकतरस्तेषां मा व्यक्तासक्तचेतसाम्। अव्यक्त हि गतिर्दुःखम् देहवाप्तिर्यवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येव योगेन ध्यायन्त उपासते तेषामहं समुद्धरता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आधस्व मयि बुद्धिं निवेशय निवसस्यि मय्येव अत ऊर्ध्वं न संशयः। अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छन्तुं धनञ्जय। अभ्यास अपसमर्थोऽसि मत्कर्मा परमो भव। मदर्थमपि कर्माणि कुर्वन् सिद्धिं वाप्यसि। अथेतदप्यशक्तोऽसि कर्तुमर्द्योगमाश्रिता। सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानाभ्यासात् ज्ञानाध्यानं वशिष्यते।
ध्यानात् कर्मफलत्याग त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखा सुखा शमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चया मय्यार्पितमनो बुद्धिर् यो मद्भक्ता स मे प्रियः यो मद्भक्ता स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च हया हर्षामर्षभयोद्वेगैर् मुक्तो या स च मे प्रियः अनापेक्षा सुचिरदक्षा उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्ता स मे प्रियः यो न हिष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् स मे प्रियः समः सौत्रे च मित्रे च तथा मान अपमानयो शीतोष्ण सुख दुःखेषु समः संगा विवर्जितः तुल्यनिन्दा स्तुतिर्मौनी सन्तुष्टो येन केनचित् अनेकेता स्थिरामति भक्तिमान् मो प्रियो नरः ये तु धर्मामृतमिदम् यथोक्तं पर्युपासते श्रद्धाधाना मत्परमा भक्तास्ते अतीव मे प्रियः ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। हरिः